तिङन्तस्थले व्यापारस्य फलस्य अपि वाच्यत्वम् आवश्यकमिति उक्तम्। इदानीं पूष्णसारे मीमांसकानां मतम् अवतार्यते। एवं सिद्ध्यतु फलव्यापारयोर्वाच्यत्वं किन्तु आख्यातवाच्यैव सा भावना न धातोः प्राधान्येन प्रतीयमानस्य व्यापारस्य धात्वर्थतायाः प्रकृतिप्रत्यार्थयोः प्रत्यार्थस्य प्राधान्यम् इति न्यायविरुद्धत्वात् तदागमे हि तद्दृश्यते इति न्यायविरुद्धत्वाच्च। एवञ्च स्वयुक्ताख्यातार्थव्यापारव्यतिकरणफलवाचकत्वं सकर्मकत्वम् आख्यातार्थव्यापाराश्रयत्वञ्च कर्तृत्वम् इति वदन्तं मीमांसकं मन्यं प्रत्याह। एवञ्च मीमांसकानां मतं मीमांसकाः अत्र मण्डनमिश्रस्य अनुयायिनः ते एव मीमांसकमन्यशब्देन उच्यन्ते। एवञ्च मीमांसकमन्यस्य अभिप्रायः फलव्यापारयोर्वाच्यत्वम् आवश्यकमिति अङ्गीकृतं। किन्तु कस्य अर्थः व्यापारः भावना इति ते वदन्ति। व्यापारस्य विषये भावना आख्यातवाच्या एव। मीमांसकमते तिङ्प्रत्ययस्य अर्थः भावना, धातोः न। प्राधान्येन प्रतीयमानस्य व्यापारस्य धात्वर्थतायाः प्रकृतिप्रत्यार्थयोः प्रत्यार्थस्य प्राधान्यमिति न्यायविरुद्धत्वात्। वैयाकरणानां मते अपि वाक्ये व्यापारस्य प्राधान्यं, मीमांसकानां मते भावनायाः प्राधान्यं। भावना एव व्यापारः इति अस्माभिः उक्तम्। एवञ्च प्राधान्येन प्रतीयमानः व्यापारः। एवं तर्हि तत्र मीमांसकानां वाक्यमस्ति, न्यायः अस्ति, प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तयोः प्रत्ययार्थप्रधानं। प्रकृतिः अत्र धातुः, प्रत्ययः तिङ्। एवञ्च उभौ अर्थं वदतः, सम्भूय अर्थं वदतः। एवञ्च प्रकृतेः अपि अर्थः अस्ति, प्रत्ययस्य अर्थः अस्ति। तत्र प्राधान्यं प्रत्ययार्थस्य। प्रकृतिप्रत्ययो सहार्थं ब्रूतः तयोः प्रत्ययार्थः प्रधानम्। एवञ्च यदि धात्वर्थः भावना इति स्वीक्रियते तर्हि प्रत्यार्थः न प्रकृतेः अर्थः। एवञ्च मीमांसकन्यायस्य विरोधः स्यात्। अतः एवं मास्तु, प्रत्यार्थः तिङर्थ एव तत्र व्यापारः भावना भवतु। तिङः एव आख्यातमिति नाम स्वीक्रियते मीमांसकैः। एवञ्च आख्यातवाच्या भावना इत्येव अस्तु। एवमेव भावनायाः प्राधान्यं स्यात् इति। तद्वत् मीमांसकानाम् अपरः न्यायः अस्ति, तदागमे हि तद्दृश्यते शब्दवत्तु उपलभ्यते तस्य ज्ञानं यथान्येषाम् इति न्यायः। शब्दवत् तु उपलभ्यते। शब्दवत् नाम शब्दवाच्यं यथा भवति तथा उपलभ्यते। तद् आगमे हि दृश्यते हि यतः तदागमे तस्य आगमे तस्य उच्चारणे तद् दृश्यते तस्य ज्ञानं यागाङ्गत्वज्ञानं यथा अन्येषां तत्र पशुना यजेत इत्यादि विषये उच्यते।
पशुना यजेत इत्यत्र पशुना इति तृतीयप्रत्ययः अत्र अस्ति। तस्य एकत्वमपि अर्थः अस्ति। पशुना इत्यत्र तृतीयायाः करणत्वम् अर्थः अस्ति, तद् एकत्वमपि अर्थः अस्ति। एवञ्च एकत्वं यागस्य अङ्गं भवति वा न वा इति सन्देहे यागस्य अङ्गं भवति तर्हि एकपशुकरणकयागः कर्तव्यः, अन्यथा न्यूनता वैकल्यं यागस्य स्यात्। एवञ्च उद्दिष्टं फलं नैव स्यात्। एवं तर्हि अर्थः कः स्पष्टतया वक्तव्यमस्ति। तत्र न्यायः मीमांसकानां शब्दवाच्यं यथा स्यात् तथा उपलभ्यते, शब्दस्य अर्थत्वेनैव प्राप्यते हि यतः तदागमे तस्य आगमे तस्य एकवचनस्य उच्चारणे सति तद् एकत्वं दृश्यते। अतः तस्य एकत्वस्य ज्ञानं कथं ज्ञानं? यागाङ्गत्वज्ञानं। यथा अन्येषां विशेषणानां पशुत्वलौहित्यादीनाम् इति। एवमेव न्यायः। तत्र पशुना इत्यत्र तृतीयाप्रत्ययेन एकत्वमपि उच्यते। अतः एकत्वमपि यागाङ्गं भवति। अतः पशुः तत्र आलभनीयः। तर्हि कीदृशः पशुः आलभनीयः? एकः एव, बहवः पशवः न आलभनीयाः। एकः एव पशुः तत्र यागे यागाङ्गत्वेन यागकरणत्वेन उपाकरणीयः अस्ति। तत्र एवम् अस्माकं वाक्येपि तिङन्तस्थले उच्चारणे कुत्र पचति इत्यादौ आख्यातस्य आगमे आख्यातस्य विद्यमानत्वे सति आख्यातं तत्र उच्चार्यते इत्यतः भावना प्रतीयते, भावना प्रतीतिः अस्ति। पुनः पाकः इत्यत्र भावनायाः प्रतीतिः नास्ति इति मीमांसकाः वदन्ति। एवं तर्हि तत्र तिङ्प्रत्ययस्य अर्थात् आख्यातस्य उच्चारणे सति भावना प्रतीयते इत्यतः तत्र पचति इत्यत्र आख्यातस्य भावनार्थः। पाकः इत्यत्र यत्र आख्यातं नास्ति तत्र भावनार्थः नास्ति, तत्र फलमेव अर्थः अस्ति इति ते वदन्ति। अतः पाकः इत्यत्र भावनायाः प्रतीतिः नास्ति। पचति इत्यत्र तिङ्प्रत्ययस्य ति इत्यस्य उच्चारणे सति भावनायाः प्रतीतिः अस्ति। अतः आख्यातवाच्या भावना। तस्याः धातुवाच्यत्वस्वीकारे एतादृश अवगमस्य तद्वत् न्यायस्य विरोधः स्पष्टः। न्यायानुसारेण मीमांसकन्यायानुसारेण शब्दवत् उपलभ्यते इति न्यायानुसारेण भावनायाः आख्यातवाच्यत्वमेव उचितम् इति। एवमेव तस्य आशयम् उक्त्वा पुनरपि कथं तर्हि सकर्मकत्वं? वैयाकरणानां मते स्वार्थव्यतिकरणव्यापारवाचकत्वम् अथवा तत्र स्वार्थ इत्यनेन स्वं धातुः स्वस्य अर्थः फलं
अस्माकं मते व्यापारः अपि एवञ्च स्वार्थफलव्यतिकरणव्यापारवाचकत्वं सकर्मकत्वम्। इदानीं मीमांसकानाम् आख्यातस्य अर्थः भावना इत्यतः सकर्मकत्वं कथं निरुच्यते? एवञ्च स्वं धातुः, धातोः अर्थः फलम्, आख्यातं धातु युक्तं भवति। एवञ्च स्वयुक्तस्य आख्यातस्य अर्थः व्यापारः अस्ति। तस्य व्यापारस्य यदधिकरणं ततः भिन्नम् अधिकरणं धात्वर्थफलस्य अस्ति तर्हि तादृशफलवाचकः धातुः सकर्मकः। अर्थात् धातोः सम्बन्धेन धातोः परत्वेन विद्यमानम् आख्यातं, तस्य आख्यातस्य अर्थः भावना, तादृशभावनायाः यदधिकरणं ततः भिन्ने अधिकरणे धात्वर्थफलं वर्तते तर्हि सः धातुः सकर्मकः। कर्तृत्वं किम्? आख्यातार्थव्यापाराश्रयत्वं कर्तृत्वम्। धात्वर्थव्यापाराश्रयत्वं कर्तृत्वम् इति न, आख्यातार्थव्यापाराश्रयत्वं कर्तृत्वम् इति ते वदन्ति। एवञ्च तेषां निन्दारूपेण मीमांसकं मन्यम्, आत्मानं मीमांसकः इति मन्यते, मीमांसकं मन्यः इति। वस्तुतः मीमांसकः नास्ति, आशयं न सम्यक् अवगच्छति इत्यादि रीत्या निन्दारूपेण मीमांसकविषये उच्यते। मीमांसकं मन्यं प्रति एवं आह भट्टोजिदीक्षितः स्वकारिकायाम् आह। तस्मात् करोतिर्धातोः स्यात् व्याख्यानं न त्वसौ तिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि। तस्मात् करोति हि धातोः व्याख्यानं, पचति इत्यस्य व्याख्यानं पाकं करोति। तत्र करोति इति उच्यते, करोति इति अपि धातोः व्याख्यानम्। असौ तिङां व्याख्यानं न। अर्थात् व्यापारः करोति इत्यनेन सूचितः व्यापारः तिङां न, तिङाम् अर्थः न, परन्तु धातोः एव अर्थः। तस्मात् इति इदानीं मनसि निधाय अभिप्रायः मनसि अस्ति, तादृश मनसि विद्यमानेन अभिप्रायेण इदानीं तस्मात् हेतोः इति उक्तं। तस्मात् हेतोः एवञ्च अभिप्रायस्थहेतोः, अभिप्रायस्थहेतुः कः अस्ति? धातोः व्याख्यानं भवति करोति इति बोधने हेतुः कः? स च इत्थं फलमात्रस्य धात्वर्थत्वे ग्रामो गमनवान् इति प्रतीत्यापत्तिः। मीमांसकानां नये धात्वर्थः फलमेव। एवञ्च गमनक्रियायाः गमनक्रिया अस्ति, तत्र गमधातोः अर्थः कः? गमधातोः अर्थः फलं। तर्हि वयं कथं वदामः? उत्तरदेशसंयोगः। उत्तरदेशः यं देशं प्रति गच्छति स देशः उत्तरदेशः। एवं देवदत्तः ग्रामं गच्छति तर्हि देवदत्तः यत्र तिष्ठति सः पूर्वदेशः, ग्रामः उत्तरदेशः। एवं ग्रामप्राप्तिः साध्यते। फलं किं? देवदत्तस्य ग्रामेण सम्बन्धः,
तत्र उत्तरदेशसंयोगः ग्रामेणसंयोगः ग्रामेणसंयोगः तत्र साधनीयः इति कृत्वा तत्र संयोगः फलमस्ति। एवं फलं मात्रं धात्वर्थः तर्हि गमनं नाम किं? संयोगः। देवदत्तः ग्रामं गच्छति तर्हि ग्रामः गमनवान् इति प्रतीत्यापत्तिः। यदि फलमेव धात्वर्थः तर्हि संयोगरूपं फलं ग्रामे अस्ति। एवञ्च तादृशसंयोगवान् भवति देवदत्त विषयकसंयोगः अस्ति। तादृशसंयोगवान् भवति ग्रामः इति कृत्वा ग्रामः गमनवान् इति प्रतीतिः स्यात् संयोगाश्रयत्वात्। ग्रामस्य संयोगाश्रयत्वात् ग्रामः संयोगाश्रयः भवति। एवं तर्हि कस्यापि एतादृशज्ञानं नास्ति, ग्रामः गमनवान् इति न कोऽपि वदति। पुनः फलानुत्पाददशायां व्यापारसत्त्वे फाको भवति इति अनापत्तिः। कश्चन पचति परन्तु फलं न उत्पद्यते, पाकः न उत्पद्यते, तर्हि पाको भवति इति प्रयोगः न स्यात्। कस्मात्? पाकः इत्यत्र धातोः अर्थः फलमेव। तादृशफलम् अत्र नास्ति। कर्ता क्रियां करोति, व्यापारः अस्ति तत्र, परन्तु पाकशब्दे तत्र व्यापारः धातोः अर्थः नास्ति। अतः पाकः किं भवति? पाकः इत्युक्ते किं भवति? तत्र विकृतिरूपफलमेव उद्दिश्यते। तादृशफलं न जायते तर्हि पाकः भवति इति प्रयोगः नास्ति। वस्तुतः फलोत्पादनाय विक्लित् उत्पादनाय कश्चन अतिश्रयणं करोति, तत्र अधस्सन्तापनं करोति, फूत्कारं करोति, अधश्रयणं करोति। एतादृशे कस्मिंश्चित् व्यापारे सति पचति इति प्रयोगः अस्ति। पचति इति प्रयोगः। तत्र पाकः भवति इति तद्व्याख्यानं। पाकः भवति इत्यत्र पाकः केवलं फलमेव तर्हि व्यापारः न तर्हि पाकः भवति इति अनुत्पत्तिदशायां व्यवहारः नास्ति। पुनः व्यापारविगमे कश्चन अपाक्षीत्, इदानीं व्यापारः नास्ति, परन्तु विक्लित्तिः फलं भवति इति विक्लित्तियुक्तः ओदनः तत्र अस्ति। एवञ्च फलम् इदानीमपि विद्यते। फलस्य सत्त्वे फलमस्ति इति कारणेन व्यापारः नास्ति चेदपि पाको विद्यते इत्यापत्तिः। पाको विद्यते इति प्रयोगः स्यात्। फलमस्ति, व्यापारः गतः। तादृशप्रयोगः लोके नास्ति। यदि पाकव्यापारः भवेत् तर्हि पाको विद्यते इति प्रयोगः। फलमस्ति इति कारणेन पाको विद्येन प्रयोगः नास्ति। यत्तु भावप्रत्ययस्य खञादेः अनुकूलव्यापारवाचकत्वात् न अनुपपत्तिः इति तन्न तत्र मीमांसकाः पूर्वपक्षेण भावप्रत्ययस्य खञादेः अनुकूलव्यापारवाचकत्वम् अस्ति। पाकः इत्यत्र पचित् धातुः, ततः परं भावार्थकः, भावे इति खञ्, तत्र खञ्प्रत्ययस्य अर्थः अनुकूलव्यापारः। धात्वर्थफलस्य अनुकूलव्यापारः
पच इति धातोः यः अर्थः फलं विक्लित्तिः तस्य अनुकूलव्यापारः खञ्प्रत्ययस्य अर्थः अतः तत्र दोषः न स्यात्। तादृशपाकः भवति इति प्रयोगः फलानुकूलविकृत्यनुकूलव्यापारे सत्येव भविष्यति। तादृशव्यापारः नास्ति तर्हि पाको विद्येत् इति प्रयोगः न भविष्यति। अतः दोषः नास्ति इति मीमांसकाः वदन्ति। परन्तु अस्माभिः पूर्वमेव उक्तं तत्र पचति इत्यत्र कर्ता अर्थः आख्यातस्य इति अस्माभिः उक्तं। तत्र तस्य कर्तृपदस्य कर्तृत्वमित्यर्थं स्वीकृत्य कर्तृत्वं नाम कृतिः एवं भावना इत्यादि रीत्या ते वर्णयन्ति। एवञ्च कर्तरि कृत इत्यत्रापि कृत् इत्यत्रापि खञ्प्रत्ययः कृत् तस्यापि कर्तरि इत्यनेन तत्र विद्यमानकर्तरि इत्येव पदं लः कर्मणि च भावे च कर्मयोभ्यः इत्यत्र स्वीक्रियते। एवञ्च तत्र कर्तरि इत्यस्य भावना इति अर्थस्वीकारः अस्ति तर्हि कर्तरि इत्यत्र कर्तृत्वे इत्यर्थे कर्तरि इति प्रयोगः इति व्याख्यानं कृत्वा कर्तृत्वं नाम कृतिः इति व्याख्यानं कृत्वा आख्यातस्य अर्थः भावना इति अर्थं स्वीकुर्वन्ति। तर्हि अत्रापि खञ्प्रत्ययस्यापि एवं तेनैव कर्तरि इति शब्देन अन्ये अस्ति इति कारणेन तत्र तस्मिन् अर्थे भवति इति कारणेन तत्रापि भावनार्थः इति कथयितुं शक्यते। एवं तर्हि भावे विधायकं किमर्थं भावे इति खञ्प्रत्ययस्य विधानं किमर्थम् एवञ्च भावे विधायकम् अनुशासनं व्यर्थं स्यात्। कर्तरि कृत इत्यत्रापि कर्तरि इति तदेव कर्तरि इति पदं लः कर्मणि भावे च कर्मकेभ्यः इत्यत्र तत्र कर्तरि इत्यस्य कर्तृत्वम् अर्थात् भावना इति अर्थः स्वीक्रियते। तर्हि कृत्प्रत्ययस्यापि कर्तरि कृत इति सूत्रेण भावना अर्थः स्वीकर्तुं शक्यते। एवञ्च भावे पुनः विधानस्य वैयथ्यं स्यात् अतः विरोधोऽपि स्यात्। एवं तर्हि एकत्र खञ्प्रत्ययस्य कर्तरि कृत् इति विहितस्य खञ्प्रत्ययस्य अनुकूलव्यापारः इति अर्थः स्वीकर्तव्यः। तस्यैव कर्तृपदं कर्तरि इति पदस्य स्वीकारेण लकाराणाम् अर्थात् आख्यातस्य भावना इति अर्थस्वीकारः इति विरोधः अपि भवति। अतः मीमांसकैः मीमांसकमन्यैः मण्डनमिश्र अनुयायिभिः यदुक्तं तद् अनुचितमिति। इदानीम् अथ व्यापारोऽपि धात्वर्थः इत्यभ्युपेयमिति चेत् तर्हि धातुत एव सकलव्यापारलाभसम्भवेन आख्यातस्य पृथक् शक्तिकल्पने गौरवम्। एवं तर्हि धात्वर्थः व्यापारः इत्यपि अङ्गीकार्यं। केवलं कृतिः आख्यातस्य अर्थः अस्तु व्यापारः धात्वर्थः इति अभ्युपेयं स्वीकर्तव्यम् इति चेत् धातुतः एव सकलव्यापारलाभः सम्भवति। सकलव्यापारसम्भवः इत्युक्ते
पचति इत्यत्र पचुधातोः भूत्कारत्व अधसन्धापनत्व यत्नत्वादि सकलरूपेण बोधः सम्भवति। एवञ्च भूत्कारः अपि धातोः अर्थः, भूत्कारः शरीरव्यापारः, अधसन्धापनं शरीरव्यापारः, पुनः यत्नः आत्मनिष्ठव्यापारः। एवञ्च आत्मनिष्ठव्यापारेण साकं शरीरव्यापाराणामपि धातुतः एव लाभः भवति इत्यतः किमर्थम् आख्यातस्य पुनः शक्तिकल्पनम्, आख्यातस्य तत्र भावनायां शक्तिकल्पनं किमर्थं, तत्र गौरवं धातुना एव सकलव्यापारस्यापि लाभः इति स्थिते सति धातुना शरीरव्यापारस्य लाभः आख्यातेन भावनायाः लाभः इति किमर्थं स्वीक्रियते। तत्र गौरवम् एकेन धातुना लभ्यस्य अंशस्य पृथक् आख्यातेन लाभः इति कथने गौरवं। पुनः पचति इत्यस्य पाकं करोति इति विवरणात्मा करोति धातोरेव व्याख्यानं विवरणं, धातोः एव विवरणं भवति करोति इति। पचति इत्यस्य विवरणं पाकं करोति, तत्र करोति इत्यपि अस्ति व्याख्यानं विवरणं, तदपि न आख्यातार्थत्वसाधकमिति भावः। करोति इत्यत्रापि कृधातुना कृतिः उच्यते, पुनः तीति अस्ति तिङ्, एवञ्च तत्र कृतेः विवरणाय कृधातुः तत्र प्रयुक्तः। अतः आख्यातार्थत्वसाधकं न, भावनायाः आख्यातार्थत्वसाधकं नास्ति पाकं करोति इति विवरणम् इति मीमांसकमतं खण्डितमत्र। मीमांसकं मन्यैः मीमांसकैः बाधकम् उक्तं तद् उद्धरन्, तादृशं बाधकम् उद्धरन् तन्मतं दूषयति नत्वसौ तिङामिति। तत्र दोषः उक्तः, कः दोषः? प्रत्यार्थः प्रधानम् इत्यस्य न्यायस्य भङ्गः, तदागमे इति न्यायस्य भङ्गः, अतः आख्यातार्थः भावना इति मीमांसकाः उक्तवन्तः। परन्तु अत्र अस्माकं मतं नासौ तिङां व्याख्यानं पक्वानित्यादौ अनन्वयापत्तेः। अयं भावः प्रकृतिप्रत्ययौ सहार्थं ब्रूतः, तयोः प्रत्यार्थस्य प्राधान्यम् इत्यत्र हि विशेष्यतया प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरप्रत्ययजन्योपस्थितिर्हेतुरिति कार्यकारणभावः फलितः। तथा च पक्वान् इत्यत्र पाकः कर्मकारकं, तवतु प्रत्यार्थः कर्तृकारकं, तयोश्च अरुणाधिकरणोक्तरीत्या वक्ष्यमाण अस्मद्रीत्या च अन्वय असम्भवः इति प्रकृतिप्रत्यार्थयोः अन्वयनियमस्यैव अभावे क्व प्राधान्यबोधकः उक्तकार्यकारणभावः। तिङां व्याख्यानं न पक्वान् इत्यादौ अनन्वयावर्तेः। पक्वान् इत्यस्य अर्थः कः? पचधातोः अर्थः फलं भवति। तवतु प्रत्ययस्य अर्थः कः? तवतु प्रत्ययस्य अर्थः कर्ता। एवञ्च पक्वान्, एवञ्च फलमस्ति
पुनः कर्ता अपि अर्थः अस्ति। तत्र प्रकृति अन्यः भवति वा पक्वान् इत्यत्र कर्तुः क्तवदुप्रत्ययस्य अर्थस्य कर्तुः अन्वयाय व्यापारः कुत्र अस्ति? अस्ति। पचति इति तर्हि तत्र ति इत्यस्य भावनार्थः भावने आक्षेपः कर्तुः। पक्वान् इत्यत्र क्तवदुप्रत्ययस्य अर्थः कर्ता एवञ्च तत्र तस्य कर्तुः अन्वयः फलेन व्यापारे एव व्यापारवानेव सः। पुनः प्रकृतिप्रत्ययो सहार्थं ब्रूतः तयोः प्रत्ययार्थस्य प्राधान्यम् इति अस्ति। तस्य अर्थः कः? विशेष्यतया प्रकृत्यर्थप्रकारकबोधं प्रति तदुत्तरपदजन्योपस्थितिः हेतुः। प्रकृत्यर्थप्रकारकबोधं प्रति अत्र प्रकृति धातुः तर्हि धातोः अर्थः फलम् एवं तर्हि धातोः अर्थभूत फलनिष्ठ प्रकारतानिरूपित विशेषता संबंधेन शब्दबोधं प्रति तदुत्तर प्रकृत्युत्तर प्रत्ययजन्योपस्थितिः हेतुः इति कार्यकारणभावः फलितः। एवञ्च पक्वान् इत्यत्र पचधातोः अर्थः फलं तादृशफलस्य प्रकारतया शब्दबोधे अन्वयः इष्यते। तर्हि पक्वान् इत्यत्र तवदप्रत्ययार्थस्य कर्तुः विशेषतया अन्वयः आवश्यकः। तर्हि तत्र प्रत्ययजन्योपस्थितिः कारणम् इति कार्यकारणभावः उक्तः। तत्र पक्वान् इत्यत्र पाकः कर्मकारकं तवदप्रत्ययार्थः कर्तृकारकम्। एवं तयोः अरुणाधिकरणोक्तरीत्या वक्ष्यमाण अस्मद्रीत्या च अन्वय असम्भवः। अरुणया पिङ्गाक्षीकः इन्या स्वमं क्रीणाति इत्यत्र आरुण्यस्य अपि द्रव्ये अन्वयः पुनः वयमपि वदामः कुत्र अन्वयः व्यापारे वा अन्वयः कर्तुः इति वदामः। तादृशरीत्या अन्ये नियमस्य अत्र स्वीकारः कर्तुं न शक्यते। एवञ्च प्राधान्यबोधकः कार्यकारणभावः कुत्र अस्ति, अन्वयः कथं भवति इति फलस्य तथा कर्तृकारकस्य अन्वयः कुत्र भवति? तादृश अन्वयबोधकः कार्यकारणभावः अस्ति वा? सम्बन्धमात्रम् उक्तञ्च श्रुत्या सात्वर्थभावयोः तदेकांशनिवेशे तु व्यापारोऽस्य न विद्यते इति भट्टपादस्य कारिका अस्ति। मीमांसकस्य कुमारिलभट्टस्य कारिका अस्ति। सम्बन्धमात्रमुक्तञ्च श्रुत्या धात्वर्थभावयोः एवञ्च शब्देन धात्वर्थस्य भावनायाश्च सम्बन्धमात्रमुच्यते। पुनः तदेकांशनिवेशे तत्र तादृशप्रकृतिप्रत्ययसम्बन्धः अस्ति। तत्र तस्य एकस्मिन् अर्थे निवेशनाय व्यापारः नास्ति, न विद्यते। एवञ्च सम्बन्धसामान्येन कारकाणाम् अन्वयः इति सः वदति। सम्बन्धसामान्येन कारकाणाम् अन्वयः एवम् अत्र अपि सम्बन्धसामान्येन कर्मकारकस्य कर्तृकारकस्य च
अन्वेह पक्वान् इत्यत्र इति कथयितुं शक्यते वा न वा न कथयितुं शक्यते कस्मात् योग्यताविरहात् योग्यता अस्ति चेदेव परस्पर अन्वेषः भवितुमर्हति तर्हि तत्र योग्यता स्यात् एवञ्च फले अन्वेषस्य योग्यता कर्तुः नास्ति फलं कर्तरि न तिष्ठति फलस्य आश्रयः कर्ता न अतः यद्यपि सम्बन्धसामान्येन अन्वेषः कारकाणामिति वदन्ति मीमांसकाः परन्तु योग्यता नास्ति तर्हि कथम् अन्वेषः एवञ्च अन्वेषः नैव भवति अतः पक्वान् इत्यत्र कर्मकारकस्य कर्तृकारकस्य च अन्वेषः नैव भविष्यति फलं कर्मरूपतया तिष्ठति कृतवदुप्रत्ययस्य कर्तृकारकत्वम् अर्थः एवञ्च अन्वेषः नास्ति क्रियात्वमेव हि कारकान्वित अवच्छेदकमिति वक्ष्यते कारकान्वित अवच्छेदकं किं क्रियात्वं कारकाणां कारकेषु अन्वेषः कस्य अस्ति व्यापारस्य क्रियायामेव एवञ्च कारक अन्वित अवच्छेदकं क्रियात्वं कारके अन्वयिनी क्रिया क्रिया एव कारके अन्वयि अन्यथा कारकं क्रियायामेव अन्वयति सर्वमपि कारकं क्रियायाम् अन्वयति अतः क्रियात्वमेव कारकान्वित अवच्छेदकम् इति पश्चात् व्याख्यानम् आगमिष्यति तदेतद् आविष्कर्तुं विवरणेन धात्वर्थक्तवत्वर्थयोः कर्मत्वकर्तृत्वे दर्शयति कृतवान् पाकमिति पक्वा इत्यस्य अर्थः कृतवान् पाकं तत्र धात्वर्थः तेषां मते फलं भवति कृतवदुप्रत्ययस्य अर्थः कर्ता एवञ्च धात्वर्थ कृतवत्वर्थयोः कर्मत्वकर्तृत्वे दर्शयति कृतवान् पाकम् इति पक्वान् इत्यस्य विवरणं पाकं कृतवान् पुनः प्रत्यार्थप्रधानम् इति मीमांसकैः न्यायः उक्तः प्रकृतिप्रत्ययोः सहार्थं ब्रूतः तयोः प्रत्यार्थप्रधानम् इति ते उक्तवन्तः वस्तुतः प्रत्यार्थप्रधानमित्यस्य यः प्रधानं सः प्रत्यार्थ एव इति वा यः प्रत्यार्थः सः प्रधानमेवेति वा नार्थः यः प्रधानं सः प्रत्यार्थः एव अथवा यः प्रत्यार्थः सः प्रधानमेव इति अर्थः नास्ति तादृश अर्थः एव न स्वीकर्तव्यः प्रकृतिप्रत्ययो सहार्थं ब्रूतः तयोः प्रत्यार्थप्रधानमिति सर्वत्र न स्वीकर्तुं शक्यते इत्याशयः क्वचिदस्ति परन्तु सर्वत्र नास्ति कुत्र नास्ति अजा अश्व छागी इत्यत्र प्रत्यार्थस्त्रीत्वस्यैव प्राधान्यापत्तेः छाग्यादेः अनापत्तेश्च अश्व अजा अश्व छागी तत्र अजा इत्यत्र स्त्रीप्रत्ययः अस्ति अश्व इत्यत्र स्त्रीप्रत्ययः अस्ति छागी इत्यत्र स्त्रीप्रत्ययः अस्ति अज इति प्रातिपदिकम् अश्व इति प्रातिपदिकं छाग इति प्रातिपदिकं एवञ्च प्रातिपदिकम् अत्र प्रकृतिः प्रातिपदिकस्य अर्थः अस्ति छागजन्तुः अस्ति तत्र अजा इत्युक्ते स्त्रीत्वविशिष्ट अज जन्तुः एव उद्दिष्टः एवञ्च अजा इति क्वचित् पदमस्ति तर्हि तत्र कस्य प्राधान्यं
प्रत्यार्थः स्त्रीत्वं भवति एवञ्च प्रत्यार्थस्त्रीत्वस्य प्राधान्यमेव अस्ति आजजन्तोः प्राधान्यं नास्ति छाग्याः प्राधान्यं नास्ति परन्तु तन्निष्ठ स्त्रीत्वस्यैव प्राधान्यमस्ति इति कथनीयं परन्तु सत्यमेव नास्ति एवं नास्ति सत्यं छागी इत्यादि प्रयोगे जन्तोः द्रव्यस्य प्राधान्यं न तु तन्निष्ठ स्त्रीत्वस्य किन्तु उत्सर्गोऽयम् उत्सर्गः भवति प्रकृतिप्रत्यो सहार्थं ब्रूतः तयोः प्रत्यार्थप्रधानमिति न्यायः उत्सर्गः सामान्यनियमः भवति उत्सर्गः विशेष्यत्वादिना बोधस्तु व्युत्पत्ति अनुरोधात् विशेष्यं प्रकृतिप्रत्यो सहार्थं ब्रूतः सन्देहः नास्ति प्रकृतिप्रत्यौ परस्परं मिलित्वा अर्थं बोधयतः परन्तु कस्य प्राधान्यं कस्य विशेष्यत्वं स्त्रीत्वविशिष्ट अस्य द्रव्यस्य प्राधान्यम् एवञ्च तत्र विशेष्यत्वम् अजरूपद्रव्यस्य न तु प्रत्यार्थस्य स्त्रीत्वस्य अतः विशेषत्वबोधः व्युत्पत्त्यनुरोधात् व्युत्पत्तिः नाम शास्त्रजन्यसंस्कारः अस्माकं शास्त्रेण कश्चन संस्कारः अस्माकं मनसि जन्यते वैयाकरणानां मते धात्वर्थफलमस्ति धात्वर्थः व्यापारः अस्ति फलापेक्षया व्यापारः प्रधानम् इति उच्यते पुनः अस्माकं व्युत्पत्तिः अस्ति वाक्ये व्यापारस्यैव प्राधान्यं धात्वर्थव्यापारमुख्यविशेषः कः शाब्दबोधः वैयाकरणानां मते नैयायिकानां मते प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः मीमांसकानां मते आख्यातार्थभावनामुख्यविशेषकः शाब्दबोधः एकैकस्यापि शास्त्रजन्यसंस्कारानुसारेण विशेषत्वादिना बोधः अत एव नैयायिकानां प्रथमान्तविशेष्यकबोधः नैयायिकानां प्रथमान्तार्थमुख्यविशेष्यकः बोधः अस्ति अतः देवदत्तः पचति इति तर्हि देवदत्तः इति प्रथमान्तार्थस्य मुख्यविशेषित्वमस्ति व्यञ्ज पाककर्तरि अभेदेन देवदत्तस्य अन्वयः अस्ति अभेदकर्ता इति कथं कर्ता लभ्यते इति चेत् तेषां मते तिङ्प्रत्ययस्य अर्थः कृतिः अस्ति पचति इत्यत्र पचधातोः फलं व्यापारश्च अर्थः ततः तिङ्प्रत्ययस्य एक संख्या अन्वित अर्थः अस्ति संख्या अस्ति संख्यायाः कुत्र अन्वयः तत्र कृतिः अर्थः अस्ति कृतिः कथम् अन्वेति प्रथमान्तार्थे तर्हि आकाङ्क्षादि वशात् एवञ्च संसर्गमर्यादावशादेव अन्वयः अतः तत्र देवदत्तः पचति इत्यत्र पचति इत्यस्य व्युत्पत्त्यनुकूला कृतिः इत्यर्थः व्युत्पत्त्यनुकूला कृतिः तदनन्तरं देवदत्तः इति पदस्य योग्यतादिसम्बन्धेन साकं तत्र स्थितिः अस्ति इति कारणेन विक्लित्यनुकूलकृतिमान् चैत्रः इति बोधः एवं
एकैकस्य शास्त्रिणः स्वकीयशास्त्रजन्यसंस्कार आश्रयेण बोधः एवञ्च व्युत्पत्तिः शास्त्रजन्यसंस्कारः। व्याकरणशास्त्रजन्यसंस्कारेण वैयाकरणानां शब्दबोधः भवति। नैयायिकानां न्यायशास्त्रजन्यव्युत्पत्त्यनुसारेण बोधः भवति। तत्र विशेषत्वं प्रकारत्वञ्च तादृशव्युत्पत्त्या एव निर्णीयते। लक्षणायाम् आलङ्कारिकाणां लक्ष्यतावच्छेदकप्रकारकः एव बोधः न नैयायिकादीनां। तत्र लक्षणा अस्ति। लक्षणा कुत्र? गङ्गायां घोषः इत्यत्र। गङ्गायां घोषः कः अर्थः? घोषः गङ्गाप्रवाहे, जलप्रवाहः गङ्गा अस्ति इति वयं जानीमः, नदी। तत्र घोषः आभीरपल्ली घोषः, घोषः न तिष्ठति। एवं तर्हि कः अर्थः? गङ्गाशब्दस्य गङ्गातीरमर्थः लक्षणया। एवञ्च गङ्गा इति पदस्य अर्थे प्रकारतया लक्ष्यतावच्छेदकं तिष्ठति। एवञ्च अवच्छेदकप्रकारक एव बोधः तत्र केषाम्? आलङ्कारिकाणां। नैयायिकानाम् एवं न। नैयायिकानां भेदः अस्ति, अतः तयोर्भेदः। एवञ्च किम्? आलङ्कारिकाणां व्युत्पत्त्यनुसारेण लक्ष्यतावच्छेदकप्रकारकबोधः। लक्षणया यः अर्थः लिप्यते सः अर्थः लक्ष्यार्थः। एवञ्च लक्ष्यार्थः तीरं भवति। एवञ्च तीरमपि गङ्गाशब्दस्य शक्ति अवच्छेदने प्रकारतया तिष्ठति। एवं तेषां तादृशप्रयोगस्य प्रयोजनमस्ति। किं प्रयोजनं? तत्र घोषस्य पावनत्वमस्ति, यतः गङ्गातीरे भवति। घोषे शैत्यमस्ति। एतादृशबोधः एतादृशप्रयोगेण, लाक्षणिकप्रयोगेण एतादृशज्ञानमपि भवति। तादृश अर्थस्य ध्वननार्थं लक्षणा स्वीक्रियते, लक्षणा अस्ति इति। नैयायिकादीनाम् एवं नास्ति। नैयायिकादीनां तत्र घोषः गङ्गाप्रवाहे न तिष्ठति, घोषः तीरे एव तिष्ठति। एवं तर्हि घोषस्य आधारत्वेन तीरमेव तत्र विशेष्यं भवितुमर्हति। एवमेव नैयायिकाः स्वीकुर्वन्ति। पुनः अस्माकं या व्युत्पत्तिः अस्ति, शास्त्रजन्यसंस्कारः अस्ति, तदनुसारेणैव अस्माकं बोधः भवति। कश्चन प्रायेण लोके या रीतिः अस्ति, या शैली अस्ति, तादृशरीत्या अर्थं न गृह्णाति। अन्यथापि तस्य व्युत्पत्तिः अस्ति। एवञ्च विपरीतव्युत्पन्नः कश्चन अस्ति इति चिन्तयन्तु। यथा खडम् आनय इत्यत्र खडम् आनय, एवञ्च खडकर्मकम् आनयनं, तत्र खडम् आनय इति प्रयोगे अस्माकं बोधः भवति। परन्तु खडः कर्मत्वम्, आनयनं कृतिः इति प्रयोगे खडम् आनय इति वाक्यं यदि प्रयुज्यते तर्हि यः अर्थः प्रदीयते सः अर्थः प्रदीयते इति कश्चन व्युत्पत्तिः
तस्येन नैयायिकस्य व्युत्पत्तिः अस्ति तर्हि स नैयायिकः विपरीतव्युत्पन्नः। लौकिकाः वयं लोकप्रयोगे खडमानय इति वदामः, परन्तु खडः कर्मत्वम् आनयनं कृतिः इति वदति। ततः खडमानय इति अर्थः तस्य जानाति तर्हि तत्र कारणं किं? तस्य व्युत्पत्तिः एव तत्र कारणम्। एवं खडः कर्मत्वम् आनयनं कृतिरित्यादौ विपेर्येणापि व्युत्पन्नानां नैयायिकनव्यादीनां बोधः। प्राचीननैयायिकाः एवं न वदन्ति, नव्यनैयायिकाः एवमपि वदन्ति खडः कर्मत्व आनयनं कृतिः इत्यादि प्रयोगेपि शब्दबोधः भवति इति। तत्र कस्य आदर्शबोधः भवति? यस्य तादृशी व्युत्पत्तिः अस्ति तस्यैव तादृशः बोधः। न तद्व्युत्पत्तिरहितानां, तादृशविपरीतव्युत्पत्तिरहितानां ततः बोधः नास्ति। खडमानय इत्येव वक्तव्यं, न तु खडः कर्मत्व आनयनं कृतिः इति प्रयोगः न कर्तव्यः। तादृशप्रयोगः कर्तुं शक्यते इति तस्य शास्त्रानुसारेण व्युत्पत्तिः नास्ति तर्हि तस्य ततः शब्दबोधः न आगच्छति। अन्येषां येषां तादृशव्युत्पत्तिः नास्ति तेषां तद् निराकाङ्क्षं तद् वाक्यं खडः कर्मत्वम् आनयनं कृतिः इति निराकाङ्क्षम् एव। आकाङ्क्षा नास्ति तर्हि पदार्थानां परस्परं सम्बन्धः नास्ति। खडः कर्मत्वम् इत्यनयोः आकाङ्क्षा नास्ति तर्हि तस्मात् कथं खडमिति अर्थः प्राप्यते। एवञ्च अव्युत्पन्नानां तादृशरीत्या न शिक्षितानां तादृशरीत्या न शिक्षितानां तत्र आकाङ्क्षा न भवति, तत्र अन्वयः अपि न भवति। अतः एव प्रधानप्रत्यार्थवचनम् अर्थस्य अन्यप्रमाणत्वात् इत्याह भगवान् पाणिनिः। अस्माकं शब्दशास्त्रस्य प्राचार्यः पाणिनिः, उपज्ञाता पाणिनिः एतद्विषये किम् उक्तवान्? प्रधानप्रत्यार्थवचनम् अर्थस्य अन्यप्रमाणत्वात् इत्याह। तदशिष्यं संज्ञाप्रमाणत्वात्। तदशिष्यम् इति अनुवर्तते, तदशिष्यम् अशिष्यमिति ततः अनुवर्तते। प्रधानप्रत्यार्थवचनम् प्रधानप्रत्यार्थवचनम् अशिष्यम्। प्रकृतिप्रत्ययौ सहार्थं रूपः तयोः प्रत्यार्थः प्रधानमिति मीमांसकैः यदुक्तं तद् अशिष्यं न पाठनीयम्। अर्थस्य अन्यप्रमाणत्वात्। अर्थस्य एवञ्च विशेष्यतया वा प्रकारतया वा इत्यादि यदस्ति तस्य अन्यप्रमाणत्वात्। अन्यत् प्रमाणं किं? व्यवहारः। व्यवहारे एव, लोकव्यवहारे एव अस्माकं प्रमाणं वैयाकरणानाम्। अतः लोकव्यवहारादेव अवगन्तव्यं विशेष्यत्वं कस्य, प्रकारत्वं कस्य इति। भगवान् पाणिनिः एवम् उक्तवान्। अतः प्रधानप्रत्यार्थ इति वचनं न कार्यम्। अर्थस्य अर्थावबोधस्य अन्यप्रमाणत्वात् व्युत्पत्त्यनुसारित्वात् इति तदर्थः इति भूषणसारे व्याख्यातम्। एवं सत्यपि नियामकापेक्षणे च
ഭാവപ്രധാനമാഖ്യാതമിതി വചനമേവ ഗൃഹ്യതാം ഇതി സുധീഭിः ഊഹ്യം. एवञ्च नियामकापेक्षणम् अस्ति. एवञ्च कस्य प्राधान्यम् इति नियामकम् आवश्यकं. तत्र नियामकं किमपि आवश्यकं. तत्र किं स्वीकरणीयम् अत्र विषये तत्र भावप्रधानम् आख्यातम् इति निरुक्तकारवचनं गृह्यताम्. निरुक्तकारवचनं स्वीकर्तव्यम् इति सुधीभिः ऊह्यम्. येषां सम्यक् धीः अस्ति तैः एवम् ऊह्यम्. एवञ्च शास्त्रादिकं सर्वमपि वयं पठामः, परन्तु शास्त्रोक्तं सर्वमपि तद्वदेव न स्वीकर्तव्यं. परन्तु तत्र नियामकादि यत्र स्वीकर्तव्यम् अन्यतः तादृशनियामकमपि स्वीकर्तुं शक्नुमः. एवञ्च निरुक्तकारवचनं भावप्रधानम् आख्यातमिति निरुक्तकारवचनं स्वीकर्तव्यम्. प्रकृतिप्रत्ययो सहार्थं ब्रूतः. सत्यं सर्वत्र न, क्वचित् क्वचित्. उदाहरणम् आख्यातं तिङन्तं. तिङन्ते भावः प्रधानम्. एवञ्च भावः प्रधानं यत्र तद् भावप्रधानम् आख्यातम्. एवं मीमांसकवाक्यस्य अपवादरूपेण पाणिनिवाक्यं स्वीकर्तव्यम्. तदागमे हि इति न्यायो विवरणञ्च अतिव्याप्तम् इत्युच्यते. तदागमे हि तद्दृश्यते इत्याद्युक्तं. तत्र आख्यातस्य विवरणम् आख्यातशब्देन आख्यातप्रयोगे तिङ्प्रयोगे एव भावना प्रतीयते इति मीमांसकैः उक्तं. तत् कथमस्ति? तादृशं विवरणमपि अतिव्याप्तिमत् भवति. तत्र अतिव्याप्तिरस्ति. कुत्र? किं कृतं पक्वं कृज्ञाविवरणं प्रतीतिश्च अस्ति पक्वमित्यत्र. किं कृतम् इति प्रश्नः, पक्वमिति समाधानं. तत्र किं कृतमिति कृशब्देन प्रश्नः क्रियते, कृधातुना प्रश्नः क्रियते. कृधातोः अर्थः भावना अस्ति. तस्य समाधानरूपेण पक्वमिति उत्तरमपि अस्ति. एवञ्च तत्रापि तादृशविवरणात् भावनावाच्या स्यात्. भावनावाच्या नन्वस्तु तिङः इव कृतामपि भावनावाच्या इति चेत् तत्र उच्यते तिङामिव कृतामपि भावनावाच्या. पक्वमित्यत्र अथवा पक्वान् इत्यत्र एतादृशस्थलेषु कृत् प्रत्ययस्य भावना अपि वाच्या. भावनावाच्या इति तर्हि एवं तिङन्तस्थले भावनावाच्या, भावना तिङ्वाच्या, आख्यातवाच्या तिङ्वाच्या इति वदन्ति. कृतन्तस्थले धातुः अस्ति परन्तु आख्यानं नास्ति. तत्र अपि भावनावाच्या. तत्र कृतन्तप्रयोगे कृत्प्रत्ययस्य अर्थरूपेण भावना अपि वाच्या. तर्हि तिङन्तस्थले आख्यातार्थत्वेन भावना वाच्या, कृतन्तस्थले कृत्प्रत्ययस्य वाच्यत्वेन भावना वाच्या इति तर्हि उभयसाधारणः धातुः
कृत्प्रत्ययः अपि धातोः भवति, तिङ्प्रत्ययः अपि धातोः भवति। एवञ्च उभयत्रापि प्रत्ययस्य अर्थः भावना इति स्वीकर्तव्यं। तर्हि उभयसाधारणस्य धातोः सः अर्थः कस्मात् न स्वीक्रियते। एवञ्च तत्र उभयसाधारणः कृत्तिङ् साधारणः धातुरेव भावनायाः वाचकः इति भावः। भवद्रीत्या प्रत्ययार्थत्वात् प्राधान्यापत्तिश्चेति द्रष्टव्यं। यदि तत्र कृदन्तस्थले कृत्प्रत्ययस्य भावनार्थः भवति तर्हि तत्र कृदन्तस्थले तेषां भावनायाः प्राधान्यं नास्ति। परन्तु यदि कृताम् आख्यातस्य तिङन्तस्य यथा भावनार्थः तथा कृतामपि भावना वाच्या तर्हि प्रत्यार्थः प्रधानमिति मीमांसकानां नयानुसारेण तत्र भावनायाः प्राधान्यं स्यात्। कृदन्तस्थले ते एवं न अङ्गीकुर्वन्ति। अतः अस्माकं वैयाकरणानां मतमेव उचितं। धातोः एव अर्थः व्यापारः, धातोरेव अर्थः फलम्। एवञ्च धातुवाच्या भावना, धातुवाच्याः व्यापारः इत्यर्थः एवमेव स्वीकर्तव्यम्।